श्रीमद् भगवद गीता अथ 6 अध्याय आत्मसंयम योग। ओम श्री परमात्मने नमः। श्री भगवानुवाच अनासीत कर्मफलं कार्यं कर्म करोति स संन्यासीच योगीच निर्ग्निर्न चक्रिय यं संन्यासमिति प्राहुर योगं तं विद्धि पाण्डव नय संन्यस्त संकल्पो योगी भवति गच्छन आरुक्षर मुनिर्योगं कर्म कारणमुच्यते योगारूढस्तस्य तसैव शम कारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसंकल्प संन्यासी योगारूढस्तदुच्यते उद्धरेदात्मनात्मानं नात्मानमवसादयेत् आत्मयो ह्यात्मनो बन्धुर् आत्मैरिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जित अनात्मनस्तु शत्रुत्वे वर्तितात्मैव शत्रुवत् जितात्मन प्रशान्तस्य परमात्मा समाहित शीतोष्णसुखदुःखेषु तथा मानापमानयो ज्ञानविज्ञान तृप्तात्मा कूटस्थो विचितेन्द्रिये युक्त इत्युच्यते योगी समलोष्ट्रास्म काञ्चन सुहृन्मित्रार्युदासीन मध्यस्थदेशबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जत सततम् आत्मानं रहसि स्थित एकाकीत चित्तात्मा निराशिरपरिग्रह शुचो देशे प्रतिष्ठाप्य स्थिरमासनमात्मना नातु श्रितं नातिजितं चैलाजिन कुशोत्तरं तत्रैकाग्रं मन कृत्वा यत चित्तेन्द्रियक्रिये उपविशासिनेच्छात् योगम् आत्मै शुद्धे समं काये शिरोग्रीवं धारयञ्चलमस्थिर सम्प्रेक्ष्य नासिकाग्रं सं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभीर ब्रह्मचारी वर्ते स्थित मन संयम्यमच्चित्तो युक्त आसीत् मत्पर युच्छनेवं सदात्मानं योगी नियतं मानस शान्तिं निर्वाण परमां मत संस्थामधीर्गच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नत न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मनेवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवासतो नेङ्गते सोपमा स्मृता योगिनो यत् चित्तस्य युज्यतो योगो आत्मनः यत्र परमते चित्तं निरुद्धं योगसो सेवया यत्र चैवात्मनात्मानं पश्यनात्मनि तुष्यति सुखम् आत्यन्तिकं यत्तद् बुद्धिर्ग्राह्यमतीन्द्रियं व्यक्ति यत्र न चैवायं यतच्चलति तत्त्वदम् यं लब्धवाचा परं लाभं मन्यते नाधिकं तत् यस्मिन् स्थितो न दुःखेन गुरुणापि न विचालति तं विद्याद दुःखसंयोगं वियोगं योगसज्ञितं स निश्चयेन युक्तव्यो योगो निर्विनचेतसा संकल्पप्रभवान् कामांस त्यक्ता सर्वान् शेषत मनसेन्द्रियग्रामं विनियम्य समन्तत शनैः शनैरूपरमेद बुद्ध्या धृतिगृहीतया आत्मसंस्थं मन कृत्वा न किञ्चिदपि चिन्तयत् यतो यतो निश्चलति मन चञ्चलमस्थिरं ततस्ततो नियमैतद् आत्मनेवं वशन्नेत् प्रशान्तमनसंहीनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतकल्पशं युच्छनेवं सदात्मानं योगी विगत कर्मश सुखेन ब्रह्मस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतास्मात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शत यो माम पश्यति सर्वत्र सर्वं च मयि पश्यति यो माम पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे प्रणश्यति
सर्वभूतस्थितं यो मां भजेत्येकत्वमास्थित सर्वथा वर्तमानोऽपि स योगी मयि वर्तते। आत्मौपमेन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः। अर्जुनोवाच योऽयं योगस्त्वया प्रोक्त साम्येन मधुसूदन यस्याहं न पश्यामि चञ्चलात्वा स्थितिं स्थिरं चञ्चलं हि मन कृष्ण प्रमादी बलवत् दृढं तस्याहं निग्रहं मन्ये वायुरिव सुदुष्करं। श्रीभगवानुवाच असंशयं महाभावो मनोदो निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येनच गुह्यते। असंयतात्मना योगो दुष्प्रापीति मे मति वशात्मना तु यतता शक्योमुपायत। अर्जुनोवाच आयति श्रद्धयापेतो योगचलितमानस अप्राप्य संसिद्धिं कामगति कृष्ण गच्छति। कच्छिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाभावो विमूढो ब्राह्मणपति। यतन्मे संशयं कृष्ण छत्तुमर्हस्य शेषत तदन्य संशयस्यास्य क्षेत्रायुपपद्यते। श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत कच्चित् दुर्गतिं तात गच्छति। प्राप्य पुण्यकृतां लोकान् उषित्वा शश्वती समा शुचिना श्रीमन्ता घेये योगो भ्रष्ट विजायते। आत्वा योगिनामेव कूले भवति धीमतां यदति दुर्लभं तरं लोके चर्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते परोदेहिकं यत्ते च ततो भूय संसिद्धो कुरु नन्दन। पूर्वाभ्यासेन तेनैव श्रियते स यशोऽपि सः जिज्ञासुरपि योगी स शब्दब्रह्माति वर्तते। प्रयत्नाद्यतमानस्तु योगी संसिद्ध किल्बिष अनेक जन्म संसिद्धस ततो याति परां गतिं। तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिक कर्मिभ्योऽधिको योगी तस्माद्योगी भवार्जुन। योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते ज्ञान स युक्ततमो मता। ओम तस्तिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयम योगो नाम 6ष्ठोऽध्याय। कृष्णार्पणमस्तु। हरे कृष्णा।